अरे ये बिटिया कहाँ गई? कुत्र अस्ति? हाँ, वदतु आम् वदतु। आम् महोदय। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवम् एवम्। निर्वृत्तम्। भवतां यदा समयः अस्ति तर्हि तद् मया एकं प्रेषितं लकारविषयकं तदस्ति, तद् भवन्तः पश्यन्तु इति मम किञ्चित् समयं निष्कासयतु तस्य कृते। तत् केवलं पठितुं नास्ति, एकं विषयं कथं वयम् उपस्थापयितुं शक्नुमः यदा इति। पठनं तु नास्ति, भवन्तः जानन्ति लकाराणाम् अर्थाः सर्वं सर्वे जानन्ति, परन्तु तस्य हौ टु प्रेजेण्ट् ए सब्जेक्ट् तद् कथमस्ति इति तद् वस्तुतः ततः द्रष्टुं शक्यते। तत्र वस्तुतः पूर्ण टेक्निकल् वक्तुं मह्यं सः सम्भाजी पाटील् दत्तवान् अस्ति, यदा सः एव तस्य अधिकं, परन्तु तद् नावयोः तदेक सङ्कल्पः, तदाधारेण कृतं तत् कार्यं। तर्हि एवमेवं शत्रुशानच् प्रत्ययविषयेपि अस्ति, तदपि अहं यदा तेषां तद् रेकार्डिङ्ग् आगच्छति अहं प्रेषयिष्यामि भवते। तद् अनन्तरं हलन्तरूपाणाम् अस्ति, एतत् सर्वं लघु लघु विषयः, परन्तु कथं प्रेजेण्ट् कर्तुं शक्नुमः एकं विषयम् इति तत्र किञ्चित् ज्ञातुं शक्यते। अस्तु, अग्रे गच्छामः। तेन निर्वृत्तम् इति विषयपर्यन्तं वयं यदा ह्यः दृष्टवन्तः, तदा इदानीम् अग्रिमः विषयः किं सूत्रं? तमधीष्टो, अरे एकनिमेषः, शेर् स्क्रीन् शेर् विस्मृतवान्, एकनिमेषः। तमधीष्टो भृतो भूतो भावी इति अग्रिमं सूत्रम्। तमधीष्टो भूतो भृतो भूतो भावी, तत्र एतेषु अर्थेषु किं भवति? तत्र किं भवति इति? तम् अधीष्टः भृतः भूतः भावी इति आदरपूर्वकव्यवहारः भवति अधीष्टः इत्युक्ते। यदा वयं लोट् लकारस्य यदा यदा अर्थाणां विवरणं कुर्मः तत्र अधीष्टशब्दः आगतः। आम्, कथमस्ति? अधीष्टसम्प्रश्नप्रार्थनार्थेषु इति अस्ति खलु, विधिनिमन्त्रणामन्त्रणाधीष्टसम्प्रश्नप्रार्थनार्थेषु इति अधीष्टशब्दः। अधीष्टशब्दस्य कः अर्थः? आदरपूर्वक, यदा किं मां व्याकरणम् अध्यापयतु इति तादृश यदा गुरूणां समीपं यदस्ति तद्। अत्र अस्माकं सूत्रसङ्ख्या का अस्ति? 1744 1744 अस्ति खलु? अस्तु, तर्हि अधीष्टः इत्युक्ते पश्यतु, सत्कृत्य व्यापारितः इत्यर्थः। अधीष्टः इत्युक्ते सत्कृत्य व्यापारितः, सत्कारपूर्वककार्ये सत्कारपूर्वकं कार्ये नियोजनम् इति अधीष्ट इत्यस्य व्यापारः। अधीष्ट इत्युक्ते सत्कारपूर्वक कार्यनियोजनम् इत्यर्थः वस्तुतः अधीष्ट इति। यदा गुरोः समीपं गत्वा भवान् मां पाठयतु इति वदति, तद्भिन्नं। कस्यापि समीपं गत्वा एकः मार्गे भिक्षुकः एकं धनिकं पृच्छति, किञ्चित् धनं ददातु इति, उभयोरपि भेदः अस्ति। एकत्र प्रार्थना अस्ति, अपत्र अधीष्टः अस्ति। यदा पिता पुत्रं वदति जलम् आनयतु, तत्र विधिः अस्ति। तर्हि एवं व्यवहारेषु भेदः। तर्हि अधीष्टः इति शब्दः। अधीष्टः सत्कृत्य व्यापारितः। भृतः नाम वेतनेन क्रीतः। भूतः नाम स्वसत्तया व्याप्तकालः इति भूतकालः। भूतः इति स्वसत्तया व्याप्तकालः इत्यर्थे तत्र भवति एवं प्रयोगः। तर्हि भावि तादृश एव अनागतकालः। यदा भूतकालः इति स्वसत्ता अस्ति, स्वसत्तया व्याप्तः कालः इति गतकालः इत्यर्थः। स्वसत्ताद्वारा व्याप्तकालः
अर्थात बीता हुआ इति वयं हिंदी भाषायां वदामः तस्मिन् अर्थे। भावी तादृश एव अनागतकालः। तर्हि एतेषु अर्थेषु तत्र किं भवति, तत्र तम् अधीष्टः भूतः भावी इति पदच्छेदः कालात् इति अनुवर्तते, कालात् इति अत्र अनुवर्तते। अनन्तरं पुनः ठञ् इति तत्र प्रत्ययः, तदनन्तरं तद्धिताः इत्यादि तत्र यथापूर्वं भवति। तर्हि सूत्रार्थः तु एवं भवति, अत्र भूत इत्येव अनुवर्तते। क्षम्यतां, द्वितीयान्तात् अधिष्ठादि इत्यर्थेषु ठञ् स्यात् इत्यर्थः। द्वितीयान्तात् शब्दात् मनोरमायाम् एतस्य अर्थः दत्तः अस्ति। पश्यतु, अत्र द्वितीयान्तात् किं किम् अस्ति, द्वितीयान्तात् अधिष्ठादिषु अर्थेषु ठञ् स्यात्, अधिष्ठादिषु अर्थेषु ठञ् स्यात् इति उक्तम्। द्वितीयान्तात् अधिष्ठादिषु, अधीष्ट भृत भूत भावी एतेषु अर्थेषु, अधीष्ट भृत भूत भावी इत्यादिषु अर्थेषु तत्र किं भवति, तत्र ठञ् प्रत्ययः स्यात् इत्यर्थः, ठञ् प्रत्ययः स्यात् इत्यर्थः। तर्हि तस्य कृते प्रथमं उदाहरणं तत्र व्यापारितः इत्युक्तं प्रेरितः इत्यर्थः, तादृशे वेदि स्वसत्तया व्याप्यमान इत्यर्थः। तत्र उदाहरणं वयं पश्यामः। मासम् अधीष्टः मासिको अध्यापकः। मासम् अधीष्टः मासिकः, एकमासस्य कृते कश्चन अध्यापकः नियुक्तः पाठयितुं। तर्हि तत्र सत्कारपूर्वक नियोजनम् अस्ति तद्, तेन कारणेन तद् अधीष्टार्थे भवति। अध्यापकः इति तत्र एकैकः यदा यदा अध्यापकं नियोजयति चेत् किं भवति, अधीष्टार्थः भवति। अन्यथा तत्र किं भवति, मासं भृतः मासिकः कर्मकरः। मासं भृतः तद् वेतनेन कश्चन कर्मकरं स्थापयति, वेतनेन एकमासस्य वेतनं दत्त्वा, तर्हि अध्यापकाय अपि वेतनं ददाति, कर्मकराय अपि वेतनं ददाति। परन्तु द्वयोः भेदः कः, अध्यापकः अधीष्टः अस्ति, भृत्यः तु भृति अस्ति, तत्र वेतनं भिन्नं भवति। तेन कारणेन गुरूणां दक्षिणा इत्युच्यते, गुरूणां वेतनं ददाति इति न वदति। परन्तु इदानीन्तनकाले भवति फीस् इत्यादि शब्दानां प्रयोगः आगतः, परन्तु पुरातनकाले तथा नास्ति। गुरोः दक्षिणा भवति, गुरोः दक्षिणा भवति, न तु गुरोः भृति न भवति, भृति न भवति। तन्खा इत्यादि शब्दानां प्रयोगः तत्र न भवति, तत्र दक्षिणाशब्दस्य प्रयोगः। तत्र पुनः द्वितीयमस्ति तत्र व्याप्तकालः। एवं तत्र किमस्ति, मासं भृतः मासिकः कर्मकरः, अनन्तरं मासं भूतः मासिकः व्याधिः, एकमासपर्यन्तं कश्चन रोगः आसीत्, मासं भूतः इत्यर्थे उत्पन्नः रोगः इत्यर्थे तत्र किं भवति, मासिकः इति शब्दः। पुनः मासं भावी इति, मासे भविष्यति, एकमासे भविष्यति अग्रे, तर्हि तदर्थं तत्र किं भवति, मासिकः इति शब्दः। तर्हि एते यदा मासिकः उत्सवः, कुत्र एकः उत्सवः भवति, यदा विजयदशमी, मासिकः उत्सवः अग्रिममासे भविष्यति, एकमासाभ्यन्तरे उत्सवः भविष्यति, तर्हि मासिकः उत्सवः इति भविष्यति इति भावी। एवं एकमासेन मम अस्वास्थ्यमस्ति, तर्हि मासिकः व्याधिः। एवमेवं भूतार्थे, भविष्यदर्थे, भृत्यर्थे, अधीष्टार्थे च ठञ् प्रत्ययः अस्ति। शब्दः एकः एव दत्तः, एक एव शब्दः तत्र दत्तः एतस्य कृते उदाहरणम्। अस्तु, तत्र सर्वं दत्तमस्ति, सूत्रे विवरणं पश्यतु। तत्र मासम् अधीष्टः मासिकः अध्यापकः, मासं भृतः मासिकः कर्मकरः, मासं भूतः मासिकः व्याधिः, मासं भावी मासिकः उत्सवः इति एते सर्वे शब्दाः अपि तत्र उक्ताः सन्ति। पुनः मासाद्वयसि यत् खञौ इति अग्रिमं सूत्रम्। मासात् वयसि यत् खञौ इत्यर्थः। यदा वयोवाचकार्थं दर्शयति, यदा कस्यचित् वयः, मासात् वयसि
यत् खञौ यत् प्रत्ययः अपि भवति खञ् प्रत्ययः अपि भवति पाक्षिकरूपेण प्रत्ययद्वयम् अत्र भूत इत्येव अनुवर्तते अत्र केवलं पूर्वशब्दात् भूत इति अनुवर्तते कालात् इति अनुवर्तते तद्धिताः इत्यादि यथा पूर्वं भवति पश्यतु मासशब्दात् द्वितीयान्तात् भूत इत्यर्थे यत् खञौ स्तः वयसि गम्ये वयसि वयसि वयः इत्यर्थे गम्ये यदा वयं जानीमः तत्र वयं स्त्री प्रत्यय प्रकरणे भी एवं पठितवन्तः वयसि प्रथमे इति सूत्रं पठितवन्तः वयसि प्रथमे इति वयसि वयोवाचक यत्र वयोवाचकत्वम् अस्ति तत्र अर्थः गम्यते तत्र मासशब्दात् द्वितीयान्तात् किं भवति भूत इत्यर्थे यत् प्रत्ययः अपि भवति खञ् प्रत्ययः अपि भवति इत्यर्थः तर्हि तत्र तस्य उदाहरणं दत्तमस्ति तस्य कृते मासिक इति शब्द मास्यः मासीनः इति उदाहरणद्वयमस्ति मासिकः शिशुः इत्यर्थः मासिनः न मास्यः मास्यः मासीनः मासद्वयस्य शिशुः एकः शिशुः अस्ति तस्य जन्मानन्तरम् इदानीं मासद्वयं जातं तर्हि सः शिशुः मास्यः शिशुः इति मास्यः शिशुः एकमासः जातः मासीनः शिशुः इति तर्हि एकमासः जातः तस्य इदानीम् इति वयः दर्शयति तदर्थं तत्सूत्रं तर्हि तत्र यत् प्रत्यये मास्यः इति रूपम् अनन्तरं खञ् प्रत्यये ईनादेशे मासीनः इति रूपं तत्र रूपद्वयं भवति तत्र स्पष्टमस्ति खलु प्रक्रिया तु यत् प्रत्यये मास इत् यस्य मास्यः मास खम्य प्रत्यये आदिवृद्धि तु नास्ति मास इति शब्दः मास ईन मासीन इति शब्दः अग्रिमं सूत्रं द्विगोर्यप् यत्र द्विगुसमासः भवति तत्र द्विगोः यप् मासाद् वयसि इति सूत्रम् अत्र अनुवर्तते भूतः इति अनुवर्तते कालात् इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् इत्यादि सर्वं तत्र भवति तर्हि तत्र कः अर्थः भवति एतस्य द्विगुसमासः भवति तत्र पश्यतु मासान्ताद् द्विगोः अर्थात् मासशब्दः अन्ते भवति तादृश द्विगुसमासः अर्थात् पूर्वशब्दः संख्यावाची भवति उत्तरशब्दः उत्तरपदं मासशब्दः भवति मासपदं भवति तादृश शब्दात् तदेव द्विगुसमासः इत्युक्ते पूर्वपदं संख्यावाची मासान्तात् द्विगोः भूत इत्यर्थे यप् स्यात् मासान्तात् द्विगोः इत्यर्थे यप् स्यात् वयसि गम्ये इत्यर्थः तर्हि तत्र उदाहरणं पश्यतु तत्र मासाद्वयसि इति अनुवर्तते द्वौ मासौ भूतौ इत्यर्थे द्विमास्यः इति प्रयोगः द्वौ मासौ भूतौ इत्यर्थे द्विमास्यः इति प्रयोगः द्वौ मासौ भूतौ इति द्विमासशब्दः द्विगु द्विमासशब्दः द्वौ मासौ भूतः इत्यर्थे द्विमासशब्दः द्विगुसमासः तस्मात् भूतार्थे यप् प्रत्ययः तर्हि द्विमास्यः इत्यर्थः अर्थात् द्वौ मासौ भूतः शिशुः इत्यर्थः द्वौ मासौ भूतः शिशुः बालः इति न वक्तुं शक्यते शिशुः इत्यर्थः तर्हि एवमस्ति तदनन्तरं पुनः अग्रे किमस्ति षाण्मासाण्यच्च इति अग्रिमं षाण्मासाण्यच्च
षण्मास्याण्यच्च पदच्छेदः षण्मासात् ण्यत् च षण्मासात् ण्यत् च तत्र अनुवृत्ति यप् वयसि भूतः कालात् इति यप् वयसि भूतः कालात् इति तत्र अनुवृत्ति अस्ति। तर्हि तत्र पश्यामः वयम् इदानीं तत्र एवमेव समानार्थे भवति। तत्र मनोरमां पश्यामः एकवारं। मनोरमायां किम् अस्ति इति पश्यतु। षण्मासा शब्दात् भूत इत्यर्थे ण्यत् च स्यात् वयसि गम्ये इत्यर्थः। अत्र चकारात् सन्निहितस्य यपः अनुकर्षणे ण्यद् ण्यति अपावेव ण्यत् यपावेव स्यातां न तु ठञपि इति उक्तं। तत्र किमस्ति यप् इति अनुवर्तते इत्युक्तं चकारग्रहणात् ठञ् इति मनोरमायाम् उक्त यत्र टेक्स्ट् मध्ये दृश्यते तेन, परन्तु मनोरमाकारः तु इष्यते तु ठञपि इति तत्र यपप्यनुवर्तते। अर्थात् प्रत्ययत्रयं भवति। अत्र किं किम् अस्ति? यप् प्रत्ययः भवति, तदनन्तरं पुनः किं किम् अस्ति? ण्यत् प्रत्ययः भवति। इदानीम् एतेन सूत्रेण ण्यत् प्रत्ययः भवति, तदनन्तरं ठञ् प्रत्ययः अपि भवति इति प्रत्ययत्रयम्। तत्र यपपि अनुवर्तते, यपपि अनुवर्तते। पूर्वसूत्रात् यपपि अनुवर्तते, ण्यत् अपि अस्ति, चकारग्रहणेन तत्र ठञ् प्रत्ययः अपि भवति इति तस्य आशयः। तत्र यप् ठञ् अनन्तरं किम्? ण्यत्। तत्र एकैकं रूपं पश्यामः वयं। तत्र विग्रहवाक्यम् अस्ति। किम् अस्ति? षण्मासिकः शिशुः इति। षड् मासान् भूतः इत्यर्थे षड् मासान् भूतः इत्यर्थे षण्मासशब्दात् प्रथमं तु ण्यत् प्रत्ययः। ण्यत् प्रत्यये नकारस्य लोपः, तकारस्य लोपः य अवशिष्यते। आदिवृद्धि षाण्मास्यः इति रूपं भवति एकं। ण्यत् प्रत्यये षाण्म्यास्यः इति रूपं भवति। यप् प्रत्यये आदिवृद्धिः न भवति, षण्मास्यः इति रूपं भवति। उभयत्रापि य एव अवशिष्यते। एकत्र आदिवृद्धिः अस्ति, अपरत्र आदिवृद्धिः नास्ति। अनन्तरं तृतीयं तु ठञ् प्रत्ययः भवति चेत् षाण्मासिक इति रूपं भवति। षाण्मासिकः इति। अस्तु। अवयसि ठञ् च, अवयसि ठन् च, अवयसि ठन् च। यत्र वयसि इत्यर्थे न गम्यमाने इति। अवयसि, अवयसि इत्युक्ते यत्र वयो अर्थः न गम्यते तत्र अस्मिन्नेव षण्मासे इति अनुवर्तते। षण्मासात् यत्, षण्मासात् ण्यत् इति अनुवर्तते। षण्मासात् ण्यत् इति अनुवर्तते। भूतः इति अनुवर्तते, कालः इति अनुवर्तते, कालात् इति अनुवर्तते। तर्हि अत्र किं भवति? षण्मासशब्दात् द्वितीयान्तात् भूते अवयसि ठञ्च स्यात् इत्यर्थः। ठञ्च स्यात् इत्यर्थः। तत्र किं किं भवति? द्वितीयान्त षण्मासशब्दात् वयसि अर्थः न अभिधेये, अर्थात् अगम्ये। वयो अर्थः अगम्ये। अवयसि भूतार्थे ठन् प्रत्ययः भवति, ण्यत् प्रत्ययः च भवति इत्यर्थः। ठन् प्रत्ययः भवति, ण्यत् प्रत्ययः अपि भवति। तर्हि एवं रूपद्वयं भवति तत्र। अवयसि ठञ्च इति। षाण्मासिको व्याधिः इति कश्चन व्याधि गत षण्मासेभ्यः अस्ति भूतकालः, भूतार्थः। यदा गत षण्मासेभ्यः कश्चन व्याधिः अस्ति, तर्हि षण्मासिको व्याधिः इति प्रयोगः। षण्मासशब्दः, षण्मासशब्दात् ठञ् प्रत्ययः, ठञ् प्रत्ययस्य इकादेशः आदिवृद्धि,
सॉरी ण्यत् प्रत्ययः आदिवृद्धि षाण्मास्य इति शब्दः भवति। षाण्मास्यः इति शब्दः भवति। ठञ् प्रत्यये तु षाण्मासिकः, ठन् प्रत्यये तु षण्मासिकः इति। ठन् प्रत्ययस्य इका आदेशः आदिवृद्धिः नास्ति, तर्हि षण्मासिकः इति रूपं भवति। ठन् प्रत्यये षण्मासिकः, ण्यत् प्रत्यये षाण्मास्यः, तत्र नित् अस्ति इति कृत्वा आदिवृद्धिः भवति। अग्रे गच्छामः। अग्रिमं सूत्रं समायाः खः इति अग्रिमं सूत्रं। समायाः खः, समायाः खः इति अग्रिमं सूत्रम्। समायाः खः तमधीष्टो भृतो भूतो भावी इति अनुवर्तते। तमधीष्टो भृतो भूतो तत्र दत्तं समाम् अधीष्टो भृतो भूतो भावी वा समीनः इति तत्र उदाहरणं दत्तमस्ति। तत्र द्वितीयान्त समा इति शब्दात् समा इत्यस्य सामान्यतः वर्षार्थः तत्र उक्तः अस्ति। समा तत्र मण्डूकप्लुति अस्ति अनुवृत्ति, तन्मध्ये द्वित्रिसूत्राणि आगतानि सन्ति। तेन कारणेन तत्र अनुवृत्ति मण्डूकप्लुत्या अनुवृत्ति भवति, कारणं तन्मध्ये एतेषाम् अनुवृत्ति नास्ति। तेन कारणेन मण्डूकप्लुत्या तमधीष्टो भृतो भूतो भावी इति कृत्स्नमेव सूत्रम् अनुवर्तते। समाशब्दात् द्वितीयान्तात् अधिष्ठादि अर्थेषु खप् प्रत्ययः स्यात् इत्यर्थः। सूत्रार्थः कः? द्वितीयान्तात् अधिष्ठादिषु अर्थेषु किं भवति? खप् प्रत्ययः भवति इत्यर्थः। खप् प्रत्ययः समा इति वर्ष इत्यर्थे प्रयुज्यते। समाशब्दः किं वदामः? समा इति वर्षः पूर्णकालः वर्षः इति तस्मिन् अर्थे प्रयुज्यते। तर्हि तत्र किमस्ति? किं समीनः इति उदाहरणं। समाम् अधीष्टः अथवा समां भृतः अथवा समां भूतः अथवा समां भावी इत्यर्थे खप् प्रत्ययः भवति। खप् प्रत्ययः भवति चेत् ईन आदेशः। समा ईन यस्यति च इति आकारलोपः समीनः इति रूपं भवति। पुनः अग्रे द्विकोः वा इति अग्रिमं सूत्रं। द्विकोः वा समायाः ख इत्येव तत्र समायाः ख इत्यर्थः। तत्र तेन परित्यज्य इति अग्रे एकं सूत्रम् आयाति 1757। तेन परित्यज्य इति 1757 इति सूत्रं पश्यतु एकवारं। तत्र 1757 इति समीपे एव अस्ति, दूरे नास्ति, तावत्पर्यन्तम् इति 1757 तेन परित्यज्य तेन परिजय्यलभ्य कार्यसुकरम् इति सूत्रमस्ति। तेन परिजय्यलभ्य कार्यसुकरम् इति सूत्रपर्यन्तम् इति। इत्यतः प्राक् निर्वृत्तादिषु पञ्चसु अर्थेषु प्रत्ययाः भवन्ति इति। तेन निर्वृत्तम् इत्यादि निर्वृत्तादिषु पञ्चसु अर्थेषु अत्र प्रत्ययाः भवन्ति इत्यर्थः। समायाः ख इत्येव। तर्हि अत्र समायाः ख इत्येव तेन परित्यज्य इत्यतः प्राक्
निर्वृत्तादिषु पंचसु अर्थेषु प्रत्ययाः भवन्ति इति मनोरमायां पश्यामः। तथा च समान्तात् द्विकोः द्वितीयान्तात् खो वा स्यात् पश्ये ठञ् इति फलितम्। तत्र अमरकोशः लिङ्गानुशासनं दत्तमस्ति। अप्सु मन समासिकता वर्षाणां बहुत्वं च इति। बहुवचनं कथं बहुवचनम् इति। आयनो अस्त्री शरत् समाः इत्यमरः। श्रमं समां समां विजायते इति सूत्रात् एकवचनमपि अस्ति। एकवचने भी प्रयोगः अस्ति इति वदति। अर्थात् बहुवचनप्रयोगः नित्यबहुवचनमिव अस्ति। यदा आपः आपः इव नित्यबहुवचनमस्ति इति वदति, परन्तु अस्ति प्रयोगः। तथापि तत्र किमस्ति, उदाहरणं किं दत्तमस्ति तत्र द्विसमीनः, तत्र द्विसमीनः इति उदाहरणं दत्तमस्ति। अनन्तरं द्वैसमिकः इति उदाहरणं दत्तमस्ति। तर्हि द्वितीया समर्थ समाशब्दात् दिकुसप्ञकात् प्रातिपदिकात् अधीष्ट आदिषु अर्थेषु वैकल्पिकः खप् प्रत्ययः भवति इति उक्तं। तत्र विकल्पेन ठञ् प्रत्ययः अपि भवति इति उक्तं। रैट्। तर्हि उदाहरणं तत्र द्विसमीनः द्वैसमिकः इति उदाहरणद्वयं। खप् प्रत्ययपक्षे द्विसमीनः इति रूपं, ठञ् प्रत्ययपक्षे द्वैसमिकः इति रूपं भवति। द्वे समे भूतः इत्यर्थे भवति। तर्हि बहुवचनान्तशब्दः अस्ति इति श्रूयते। यदा पाणिनेः लिङ्गानुशासने भी बहुवचनरूपेण दत्तमस्ति, अमरकोशे भी बहुवचनरूपेण दत्तमस्ति, परन्तु पाणिनेः एव समां समां विजायते इति सूत्रे समाशब्दः एकवचने भी प्रयुक्तः अस्ति। तर्हि किं स्वीकर्तव्यम् इति चिन्त्यम्। अर्थात् लिङ्गानुशासने बहुवचनस्य प्रयोगः उक्तः अस्ति, परन्तु अष्टाध्याय्यां तु एतदपि अस्ति, एकवचनस्य प्रयोगः अपि अस्ति। तेन कारणेन तत्र एवं मम ध्वनिः श्रूयते न? ओ मम अत्र काचित् मम एक भ्रमः जातः, मम ध्वनिः श्रूयते। अस्तु। रात्र्यः संवत्सराच्च इति अग्रिमं सूत्रम्। रात्र्यः संवत्सराच्च। तत्र पंचसु अर्थेषु एतस्य प्रयोगः तदपि उक्तं। तत्र यदा अग्रेपि तदर्थं भवति। यदा चत्वारः अर्थाः तु वयं पूर्वं दृष्टवन्तः, तेन निर्वृत्तम् इति एकः अर्थः इतोपि तेन सह युज्यते, तदेव पंचसु अर्थेषु इति वदति। अधीष्ट तत्र अस्ति खलु, अधीष्ट भृत भूत भावी इति चत्वारः अर्थाः तु आगताः। तेन सह तेन निर्वृत्तम् इति एकोपि अर्थः तत्र स्वीकर्तव्यः। तदेव तत्र मनोरमायाम् अस्ति। तेन निर्वृत्तं तमधीष्टः भृतः अनन्तरं भूतो भावी इति पंचसु इति अर्थः। येषां यथा योग्यम् अन्वयः करणीयः, योग्यानुसारम् अन्वयः करणीयः। तावत्। अस्तु। रात्र्यः संवत्सराच्च इति अग्रिमं सूत्रं। दिगोः इत्येव तत्र रात्र्यः संवत्सरात् इति रात्रि अहन् संवत्सर एतदन्तात् दिगोः निर्वृत्तादिषु अर्थेषु पंचसु अर्थेषु खप् प्रत्ययः वा स्यात् पक्षे ठञ् इति सूत्रार्थः। किमपि वक्तव्यं नवीनं नास्ति, समानमस्ति। पश्यतु, सूत्रार्थः स्पष्टः। के शब्दाः? रात्रि, आहन्,
संवत्सर एतदन्ताद् द्विगोः प्रवृत्तादिषु अर्थेषु किं भवति हो वा स्यात् इत्यर्थः खप् प्रत्ययः विकल्पेन स्यात् इत्यर्थः पक्षे ठन्य पक्षे ठन्य अग्रे तर्हि किं भवति तस्य उदाहरणं किमस्ति किं किम् उदाहरणं दत्तमस्ति द्विरात्रीणः न तत्र किं किम् अस्ति द्विरात्रीणः द्वैरात्रिकः द्विरात्रीणः द्वैरात्रिः इति एकम् उदाहरणं द्व्यहीनः द्वयहनीकः इति अपरम् उदाहरणं समासान्तविधेः अनित्यता न टच् टच् विषय तत्र न भवति द्विसंवत्सरीणः इति एवम् उदाहरणानि दत्तानि सन्ति प्रथमं द्विरात्रीणः इति द्विरात्रशब्दः द्विरात्रशब्दात् खप् प्रत्ययः खप् प्रत्यये सति ईनादेशे द्विरात्रीणः इति रूपं भवति अनन्तरं पुनः द्विरात्रिशब्दात् द्विरात्रि अधीष्टादि अर्थात् विग्रहवाक्यं तु स्पष्टमस्ति द्विरात्रि अधीष्टः वा द्विरात्रि किमपि योग्यतानुसारं तत्र करणीयं द्वे अहनि अधीष्टः इति द्वे अहनि अधीष्टः इत्यर्थे द्व्यहन् इति शब्दात् ठञ् प्रत्ययः इक आदेशः द्वयन्निकः इति रूपं भवति ऐच्छागमः भवति खलु तत्र द्वि इति भवति चेत् ऐच्छागमः भवति वयं जानीमः इतः पूर्वं वयं वैयाकरणः इत्यादिषु यत् कृतवन्तः तदेव द्विसंवत्सरीणः इति द्वौ संवत्सरौ अधीष्टः द्वौ संवत्सरौ अधीष्टः इत्यर्थे द्विसंवत्सरीणः द्विसंवत्सरीणः इति संख्यायाः संवत्सरसंख्यस्य च इति अग्रिमं सूत्रम् संख्या अनन्तरम् उत्तरसंवत्सरशब्दः भवति संख्यायाः उत्तरपदस्य वृद्धिः स्यात् ञितादौ इति प्रकरणं भिन्नं सप्तमाध्यायस्य सूत्रमेतत् तत्र शब्दद्वयं भवति एकत्र समासः भवति तत्र द्विगुसमासस्य किञ्चित् विशेषविषयः सप्तमाध्यायस्य तृतीयपादस्य सूत्रमेतत् संख्यायाः संवत्सरसंख्यस्य च इति संवत्सरस्य तत्र कस्मिन् कस्मिन् अर्थे प्रासङ्गिकं सूत्रं प्रासङ्गिकं ञितादि प्रत्यय ञित् णित् कित् प्रत्यये परे तत्र उत्तरपदस्य किति तद्दिदे चमातेः अचो ञिडि भवन्तः जानन्ति ते सर्वे पूर्वं यदा वयम् अनुवृत्तिं कृतवन्तः ते सर्वे अनुवृत्तयः अत्रापि भवन्ति एवं संख्यावाची शब्दः तस्मात् उत्तरपदः संवत्सरः तथा संख्यावाची शब्दः एकं तु संवत्सरशब्दः अन्यथा संख्यावाचकशब्दः पूर्वशब्दः संख्यावाची भवति उत्तरपदम् एकं तु संवत्सरशब्दः अन्यथा अपरः संख्यावाचकशब्दः अपरः संख्या यदा तत्र उदाहरणं द्वे षष्टि इति द्विषाष्टिकः तत्र पूर्वमपि संख्या अस्ति उत्तरपदमपि संख्या अस्ति तर्हि तादृश अर्थात् संख्यायाः तत्र संवत्सर अनन्तरं संख्यस्य इति तत्र भवति चेत् किं भवति उत्तरपदस्यापि वृद्धिः भवति उत्तरपदस्य वृद्धिः भवति तत्र द्विसंवत्सर ठञ् प्रत्ययः भवति चेत् द्विसांवत्सरिकः इति भवति उत्तरपदस्य वृद्धिः भवति द्विसांवत्सरिकः इति एवमेवं द्वे षष्ठी भृतः द्विषाष्टिकः अहं पश्यामि एतत् सूत्रम् अहं किञ्चित् श्वः इतोपि किञ्चित् एकवारं विवरणं करोमि इदानीम् एषः समयः समाप्तः अस्ति अहम् अत्र समापयामि इदानीम् अद्य वयं श्वः प्रातःकाले अहम् एतेन सूत्रेण सह आरम्भं करिष्यामि निरञ्जन इदानीं भवान् अग्रे एतद् ओन् न करोतु आं महोदय इदानीं वयं